श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। हरि ओम। आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सवितारथेन देवो जाति भुवनानि पश्यन् विद्युद्दामसमप्रभां मृगपतिस्कन्दस्थितां भीषणां कन्याभिः करवालखेटविलसद्दस्ताभिरासेवितां हस्तैश्चक्रगदाशिखेटविशिखांश्चापङ्गुडन्तरजनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। प्रातः पूजनार्थे गन्धाक्षतपुष्पैः सम्पूज्य अथ धूपः वनस्पतिरसोद्भूतो गन्धाढ्यो गन्ध उत्तमः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपमाघ्रापयामि साज्जञ्जवर्ति संयुक्तं वह्निना योजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरापः दीपं दर्शयामि दीपानान्तरेण नैवेद्यं निवेदयामि। चतुष्कोणमण्डलं